श्रीगुरुभ्यो नमः। हरि ओं। नेत्राजन्यः केतवाय स्वाहा, नारायणाय स्वाहा, माधवाय स्वाहा, गोविन्दाय नमः, विष्णुवे नमः, मत्सोदराय नमः, त्रिविक्रमाय नमः, पावनाय नमः, श्रीधराय नमः, ऋषिकेशाय नमः, पद्मनाभाय नमः, दामोदराय नमः, संकर्षणाय नमः, वासुदेवाय नमः, प्रच्छन्नाय नमः, रुद्राय नमः, पुरुषोत्तमाय नमः, दोक्षिताय नमः, नारसिंहाय नमः, अच्युताय नमः, जनार्दनाय नमः, उपेन्द्राय नमः, हरये नमः, श्रीकृष्णाय नमः, श्रीकृष्णपरब्रह्मणे नमः। उत्तिष्ठन्तो पदविधाजाः ये देवं बालकाः ये तेषां विरोधेन ब्रह्मकर्मसमारभेत्। ॐ भूः ॐ भुवः ॐ सुवः ॐ महः ॐ जनः ॐ तपः ॐ सत्यम् ॐ दक्षवदृढेऽन्यम् हर्गो देवश्रीमहि धियो यो नः प्रचोदयात्। ओमापोज्यतिरसमृतं ब्रह्मवोर्भुवस्वरम्। श्रीभगवताग्नेय भगवद्रीतिरन्दुवे सोपने तृतीयमुहूर्ते श्रीमहाविष्णुराग्नेय प्रवर्तमानस्याद्य ब्रह्मणः तृतीयवरार्धे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बोद्वीपे भरतवर्षे भरतखण्डे मेरोः दक्षिणदिग्भागे श्रीशैलस्य वायुदिग्भागे महानद्योर्मध्यदेशे अस्मिन् वर्तमानं व्यावहारिक चान्द्रमानेन श्रीब्रह्मनामसंवत्सरे शुभपक्षे शुभतिथौ शुभवासरे शुभनक्षत्र शुभयोग शुभकरण एवङ्गुणविशेषण विशिष्टायामस्यां शुभतिथौ सिद्धमानस्य गोत्रस्य नामस्य गौतमगोत्रस्य गोपालाचरणस्य सत्यवतीनान्यस्य यामिनीनान्यस्य धामिनीनान्यः कुटुम्बानां गौतमगोत्रस्य मणिरामाचारणस्य लक्ष्मीनरसिंहानन्दः कुटुम्बानां गौतमगोत्रस्य कृष्णमाचारणस्य सूर्यमणिनान्यस्य ऐश्वर्यानन्दस्य हेमन्तः कुटुम्बानां ब्रह्मगोत्रस्य अमरदीपनान्यस्य कल्याणीनान्यस्य अक्षितलक्ष्मीनृतिकानन्दः कुटुम्बं सनातनगोत्रस्य अशोकचरण लक्ष्मीनाम सन्तोषकुमारनाम्यस्य नवज्योतिनाम्यस्य कार्तिकेयानन्दस्य भानुप्रियानन्दस्य स्वातीनन्दः कुटुम्बानाम् उपनीलगोत्रस्य अशोक्यानन्दस्य रूपालीनन्दस्य कौशिकनन्दस्य तुरल्यतनन्दः कुटुम्बानां सुवर्णशिवगोत्रस्य चन्द्रमूर्तिनन्दस्य वैशालीनन्दस्य सहकुटुम्बानां पालपडगोत्रस्य वेङ्कट रमणारेड्डं श्रीदेवीनं साईमनस्विनं साईमनोजनं सहकुटुम्बानां जलधारगोत्रस्य नारायणनन्दस्य अनुपणसिजान्तं कृष्णादयनं सहकुटुम्बानां पालपुरगोत्रस्य कृष्णरेड्डं सोमानं साईप्रीतं रेड्डं सहकुटुम्बानां मिलितगोत्रस्य शरच्चन्द्ररेड्डं सुप्रियां विवेकानन्दस्य शोभा भगवान् रेड्डं शोभानं सहकुटुम्बानां कर्दनगोत्रस्य हर्षवर्धन रेड्डं मनीषानं नरसिंहरेड्डं हिन्दुमतीनं सहकुटुम्बानां साङ्ख्यानगोत्रस्य श्रीशरणन्दस्य विजयलक्ष्मण श्रीकण्ठं सरोजानन्दस्य वर्णिकानं श्रीनाथनं द्रवन्तिनं सहस्रं सहकुटुम्बानां कश्यपगोत्रस्य मुकेश जयसिंहं सोनीनं विकासं अभिषेकं सहकुटुम्बानां चिरकुणगोत्रस्य चिरकुणगोत्रस्य महिपाल रेड्डं मञ्जुरनन्दस्य यशवन्तरेड्डं कवितानं सहकुटुम्बानां सौरसेनगोत्रस्य मनोचरणन्दस्य सुजातानं कृष्णानन्दस्य बालाजी वेङ्कटनं सहकुटुम्बं धामेशगोत्रस्य वेङ्कटरमणनन्दस्य लक्ष्मीनं सहकुटुम्बानां अपोनसगोत्रस्य वंशीकृष्णं हिमजनं सहकुटुम्बानां वैद्यमहर्षगोत्रस्य विजयकुमारनन्दस्य कल्याणनन्दस्य विष्णुवर्णिकानन्द युवानन्दनं सहकुटुम्बानां विवृतचट्टगोत्रस्य विकासानन्दस्य पावनीनन्दस्य लक्ष्मीशनं विवाहनं सहकुटुम्बानां अक्षतगोत्रस्य भानुशङ्करनायकनन्दस्य अनितानायकनन्दस्य रवि आनन्दनायकनन्दस्य निजनायकनं सहकुटुम्बानां मिगुलपालगोत्रस्य मल्लेशनन्दस्य नागमणिनन्दस्य परमेश्वरनन्दस्य साहित्यानन्दस्य माधवनं सहकुटुम्बानां विपलगोत्रस्य नागवेङ्कटसञ्जीवनन्दस्य मोनिकानन्दस्य ज्ञानजितेन्द्रानन्दस्य वेङ्कटरामनन्दस्य श्यामरानन्दः कुटुम्बानां चनकगोत्रस्य नरेशनन्दस्य नागरानन्दस्य मनेश्वरनन्दस्य सात्विकनन्दस्य मन्विकनन्दस्य मनम्मानन्दः कुटुम्बानां पैलिपालगोत्रस्य बाबूरानन्दस्य शिवकुमारीनन्दस्य कृष्णगिरनन्दस्य विनयकार्तिकनन्दस्य दीप्तिमाजनन्दस्य कियानन्दस्य रोहितनन्दः कुटुम्बानां पशुपतिगोत्रस्य सत्यनारायणस्य चन्द्रकरानन्दस्य नवीनकुमारनन्दस्य सुनीतानन्दस्य सहर्षं दक्षिणानन्दः कुटुम्बानां व्यारकुलगोत्रस्य मोहन रेड्डंस्य वाणीनन्दस्य ऋषिकेश रेड्डं सहकुटुम्बं चिरकुणगोत्रस्य वेणुगोपाल रेड्डंस्य उमादेवी नन्दस्य हर्षवर्धन रेड्डंस्य हरिवर्धन रेड्डं सहकुटुम्बानां बसवनगोत्रस्य शिवप्रसादनन्दस्य स्वातीनन्दस्य सौरचैतन्यं सुब्बारावनन्दस्य वेङ्कटरमणानन्दस्य सहकुटुम्बानां भरतगोत्रस्य फणिरामनन्दस्य जयेश्वरनन्दस्य वेङ्कट श्रीकानन्दस्य सहकुटुम्बानां पद्मनाभगोत्रस्य शिवप्रसादनन्दस्य स्वातीनन्दस्य रूपाणं वेङ्कटरमणं सहकुटुम्बानां भारतगोत्रस्य फणिरामनन्दस्य देशोनन्दस्य वेङ्कटश्रीकानन्दं सहकुटुम्बानां गौण्यगोत्रस्य नरेन्द्रगौण्यस्य
अनितानंदिस्य शशिधरगौंडन्दिस्य सतीशगौंडन्दिस्य उदरगानंदिस्य आदित्यगौंडन्दिस्य कृतिकानंदिस्य विनयकुमारगौंडन्दिस्य अवन्तिकानंद कुटुंबानां कौंडिन्यपत्रस्य श्रीधरगौंडन्दिस्य राधिकानंदिस्य सौम्यानंदिस्य विजयसाईगौंडं द्राव्यानंद कुटुंबानां कौंडिन्यपत्रस्य नागभोजनगौंडं स्वरूपगौंडं साहित्यं साहित्यगौंडं संगीतानंद कुटुंबं जगदाभरणगोत्रस्य वेंकट मूर्तिनंदिशरणनंदिस्य फल्गुनंद कुटुंबानां ब्राह्मणजगतस्य संदीप नंदिस्य श्रावणनंद श्रेयांदनंद कुटुंबानां भास्वरन ब्रह्मजगतस्य नागराजनंदिस्य श्रीधरन शिवकुमार नंदिस्य आकांक्षानंद कुटुंबानां रविगुडगोत्रस्य चंद्रमौलिनंदिस्य वक्रादेवीनंद पृथ्वीनंद लक्ष्मण निर्वेनंद कुटुंबं नागस्यगोत्रस्य शांतिस्वरूपपात्रनंदिस्य प्रभारिणंद दयानंद कुटुंबानां मिथुनगोत्रस्य ईश्वर रावण सत्यवचनं लोकेश नित्यन गुरुचरणनंदिस्य मिहिरन किशोरन श्रीधरन निक्रान श्रीगीतन गांधीनंद नित्य निदेशनंद कुटुंबानां आत्रेय गोत्रस्य सूर्यनारायणमूर्तिं गरुडश्रेणं दहकुटुंबानां कौंडिन्यगोत्रस्य कनकटं सीतानंद ऋत्विकनंद दैरक्षितानंद दहकुटुंबानां उपनीलगोत्रस्य शिवशंकररेड्डिनंदिस्य जोष्टानंदिस्य सहिष्ठानंद रविनंद दहकुटुंबानां तिलकरगोत्रस्य पवनकुमारनंदिस्य पद्मावतीकरणमेनं धान्यनं दहकुटुंबानां वसिष्ठमहाशिवगोत्रस्य किरणकुमारनंदिस्य प्रियंकानंदिस्य इक्षितानंद जयरामनं दहकुटुंबानां दक्षिणमहानुगोत्रस्य शंकरनंदिस्य लक्ष्मीदेवीनंदिस्य मनोहरनंदिस्य भानुतेजनंदिस्य महिरनं गौतमनं दहकुटुंबानां मार्कण्डेयगोत्रस्य अच्युतारानं जवर्णनं जभेदनं जरिदनं दहकुटुंबानां भारतुलसगोत्रस्य साम्बशिवदीपकनं जयरदनं श्रावणं सत्यनं प्रभादेवीनं दहकुटुंबानां वसिष्ठमहाशिवगोत्रस्य साईदिनेशनंदिस्य श्रावणनं रिहानं दहकुटुंबानां मार्कण्डेयगोत्रस्य राममोहनदावनंदिस्य रेणुकानं दैविकनं प्रीतनं दहकुटुंबानां चन्द्रगुडगोत्रस्य संतोषकुमारं रजितानं वेंकटम्मनं दहकुटुंबानां गौतमगोत्रस्य भट्टाभिरामादनं माधवनं दहकुटुंबानां भारतगोत्रस्य रविचंद्रनान्यस्य रामानिलनं दहकुटुंबानां मातृगोत्रस्य मंत्रं लक्ष्मीदेवी लक्ष्मीलक्ष्मणं दहकुटुंबं निर्गुणगोत्रस्य रवीन्द्रनारायणं सुभाष निहारकरणं कार्तिकरणं अवसमरणं नागेश्वरं दहकुटुंबानां कष्टपरिशोधस्य सविशानं दहकुटुंबानां कष्टपरिशोधस्य प्रवीणकुमारं सवानं ऋत्विकनं मानसनं दहकुटुंबानां मुत्यंपेडगोत्र सरोजिनी भाईनंस्य भाग्यानंस्य श्रीनिवासनं कवितानं सिद्धार्थनं दहस्रणं दहकुटुंबानां सौराजगोत्रस्य इंदिराबाईनंस्य मोहन शिवकुमारनं सतीनं अभिषेकनं दहकुटुंबानां पुलिगोत्रस्य राजेन्द्रनंस्य तिरुमलं नितीशं प्रणीशं दहकुटुंबानां गुरुसारगोत्रस्य अभिषेकं रेणुकानंस्य अथित्रिणं रियांसं दहकुटुंबानां भारतगोत्रस्य तत्तुषानं मानस विनायकनं दहकुटुंबानां मार्कण्डेयगोत्रस्य श्रीकान्तनंस्य महेश्वरं अक्षितं आरुषं दहकुटुंबानां चोलोलगोत्रस्य विश्वनाथ प्रताप यदनं रुद्रानं श्रीयांसं नितीक्षयतनं दहकुटुंबानां पद्मनाभगोत्रस्य अजयकुमारं धरधनंस्य हरीष्टंस्य विक्टोरियानं धियानं नित्यानंद दहकुटुंबानां पाण्डवगोत्रस्य बालकृष्णानंस्य मंजुलानंस्य नीरजानंस्य श्रेयस्कनंस्य मेजसनं देवानंद दहकुटुंबानां वरकर्षगोत्रस्य सत्यवती देवीनंस्य फणिकुमारनंस्य श्रीगौरीनंस्य निष्कानं दर्शनंस्य पार्थधारतनमेलवर्णं ध्रीणानंद दहकुटुंबानां गोगार्लगोत्रस्य दयानंदनंस्य वरलक्ष्मीनंस्य वाणिज्यनंदनंस्य नागराजु यादवनं दहकुटुंबानां गोलमारगोत्रस्य रोशननंदिस्य इंद्रनंस्य अक्षितनिष्ठानं दहकुटुंबानां कण्डुकुलगोत्रस्य साईकरणंस्य प्रतिभानंस्य जन्मगनंदानं दहकुटुंबानां पूतलगोत्रस्य नरसिंहानंस्य विजयलक्ष्मणंस्य चंद्रशेखरं लतानं दहकुटुंबानां पूतलगोत्रस्य गीताश्रीनंस्य राजनंस्य चंद्रहारिणं वनरमेनं दहकुटुंबानां भारतगोत्रस्य रतन भाट संजयनंस्य ऐश्वर्यं मंडितानंस्य कार्तिकेयनंस्य दहकुटुंबानां जवळगोत्रस्य शंकररावनंस्य शोभा राणीनंस्य शिवकुमारनंस्य राधिकानंस्य गायत्रीनंस्य महेशनंस्य रियानंस्य दहकुटुंबानां कौंडिन्यगोत्रस्य जयराम गौडनंस्य राणीनंस्य अरुणकुमारनंस्य निकितानंस्य हर्षवर्धनंस्य दहकुटुंबानां चंद्रपालगोत्रस्य हरिप्रसाद रेड्डं ज्योतिन जितेन्द्र प्रसाद रेड्डी विनीत प्रसाद रेड्डं दहकुटुंबानां परशुरामगोत्रस्य जयकुमारनंस्य लतादेवीनंस्य रत्नमार्यनं दहकुटुंबानां कौंडिन्यगोत्रस्य वासगौडनंस्य काव्यानंस्य प्रणवीनंस्य यशस्विनं दहकुटुंबानां आरुट्लगोत्रस्य हनुमन्तरावनंस्य लक्ष्मीनंस्य पार्थानंस्य स्वातिनंस्य रुक्मिणीनंस्य आदित्यानं दहकुटुंबानां सनातनगोत्रस्य रघुचारिनंस्य लावण्यनंस्य दीपकनंस्य पवननंस्य चंद्रचारिणं दहकुटुंबानां सनातनगोत्रस्य लोकश्रीनंस्य रुणनंस्य बेन्नलानंस्य जयमानं दहकुटुंबानां गोत्रस्य कोटीश्वरनंस्य शेषकुमारनंस्य वेंकटसाईनंस्य हर्षितानंद दहकुटुंबानां गार्गे गोत्रस्य संध्याराणीनंस्य रवीनंस्य भास्करनंस्य दहकुटुंबानां पालकय गोत्रस्य
सोमयानन्यस्य रूपादेवीनन्यस्य शरण्यनन्यस्य नितीशनन्यस्य दिनेशनं सह कुटुम्बनं शोभादस्य दैकिरणन्यस्य हेमलतनन्यस्य नीलधनन्यस्य भक्तनं सह कुटुम्बनं मुद्रुपालगोत्रशुद्धाकरेणं द्रवधनन्यस्य वंशीकृष्णनन्यस्य हरिदिव्यनन्यस्य स्वरादेवीनं समयुघनं सह कुटुम्बनं टङ्कुटोरिगोत्रस्य वरुणकुमारेणं सुष्पनं तन्मयनं मदन्मोहनं पौरक्षदेवनं सह कुटुम्बनं कौण्डिन्यगोत्रस्य धनचक्रं गौण्डनन्यस्य राजेश्वरनन्यस्य हर्षवर्धन गौडनं सहकुटुं सनातनगोत्र सिद्धार्थनन्यस्य प्रियदर्शनं शोभारणं सहकुटुंबनं मोदनगोत्रस्य रामभूपतिनं श्रावणनन्यस्य गोवर्धनरेड्डं विजयलक्ष्मणं सहकुटुंबनं मार्कण्डेयगोत्रस्य वेणुगोपालनन्यस्य वाणीश्रीनं वेणित्रं रत्यशनं सहकुटुंबनं कुमारगोत्रस्य अच्युतरेड्डं भक्तानां राजेश्वरनं अमृतनं सहकुटुंबनं बेदपालगोत्रस्य रविशङ्करनन्यस्य वज्रेण समा महेश्वरं विजयलक्ष्मणं सहकुटुंबनं वशिष्ठगोत्रस्य विश्वनाथरवीन्द्ररामस्य निर्गुणं सचेतनं सहकुटुंबनं भारतगोत्रस्य मधुनारायण निग्रहणं सहकुटुंबनं काशीगोत्रस्य रमादेवीनं समनाजनं सूर्यरामं सहकुटुंबनं कौण्डिन्यगोत्रस्य श्रीहरिहर भास्कर पल्लंराजशर्मनन्यस्य मीनाक्षीदेवीनन्यस्य तेजस्विनं सहकुटुंबनं टाकुटोलगोत्रस्य सन्तोषरेड्डनन्यस्य यश्रेड्डनन्यस्य हंसिनीरेड्डं रजतरेड्डं सहकुटुंबनं कौण्डिन्यगोत्रस्य वासनगौडनन्यस्य साई ज्योतिनन्यस्य श्रीपाठं दक्षिणं सावित्रिनं सहकुटुंबनं टङ्कुटोलगोत्रस्य सन्तोषरेड्डनन्यस्य यश्रेड्डनन्यस्य हंसिनीरेड्डनन्यस्य रजतरेड्डं सहकुटुंबनं मुनुगोडगोत्रस्य वीरप्रवीणेन चैतन्यनामस्य आरक्ष निर्माणं सहकुटुंबनं शिवगोत्रस्य चन्द्रकुमारं शल्लानं सूर्यकुमारं गातियनं सहकुटुंबनं नागेन्द्र महालिगोत्रस्य रजतकुमारस्य मनीषं रेणुकानं धीरनं ध्रुवनं गौतमकुमारं सहकुटुंबनं गौतमगोत्रस्य मणिकुमारं सौजन्यनस्य वेङ्कटनागरदेशं सहकुटुंबनं सूर्यकुलगोत्रस्य राजेन्द्रं सुरेखानस्य शिवरामकृष्णप्रसन्नं बालाजप्रसन्नं कलावदनं सहकुटुंबं धनञ्जयगोत्रस्य वीरवेङ्कट सत्यनारायणवर्मनस्य वाणिनन्यस्य सुजनवर्मन् लक्ष्मीचितनयनं श्रीशेनं सहकुटुंबनं प्रतिष्ठगोत्रस्य वेङ्कटसोनशिल्पानं ध्यानदर्शनं सहकुटुंबं श्रीवत्सगोत्रस्य जगन्मोहननाथनस्य भावनं साईमानसनस्य भारतनं सहकुटुंबनं राजनानगोत्रस्य श्रीकल्याणं सुधानं श्रीवैष्णवं सहकुटुंबेणोरगोत्रस्य अश्विन रेड्डिनन्यस्य पावनीनन्यस्य टीनारेड्डनन्यस्य रियान्षड्नन्यस्य सहकुटुंबनं पेदरगोत्रस्य राकेशनं सहकुटुंबं गोणालगोत्रस्य दुर्गाप्रसन्नं सुब्रह्मण्य यशवन्तवेङ्कटसाईकुमारस्य शामिका गौरीप्रियानं सहकुटुंबानं सुवर्णसगोत्रस्य अग्निमित्रश्रुतीनं सहकुटुंबं ज्ञानेश्वर दत्तमानं सहकुटुंबनं परिगोत्रस्य अरुणकुमारस्य पपीजनं गुणाद्यानं गुणवर्धनं सहकुटुंबनं परिगोत्रस्य अनिलकुमारस्य सत्यसप्तानस्य प्रतीक्षानस्य वंशिकानस्य चन्द्रकलानस्य सहकुटुंबानं चिरकुलगोत्रस्य मोहनरेड्डनस्य अच्युतानस्य श्रीरवनीतनस्य श्रीलक्ष्मणनस्य राजारेड्डन सहकुटुंबानं कमलगोत्रस्य रघुगौडनस्य मंगमनं साईरामगौडनं दलजनं सहकुटुंबं तिरुचट्टगोत्रस्य वेङ्कटगुरुचरणं कार्तिकनस्य मधुरिमानन्यस्य महालक्ष्मी साईदत्तं श्रीनाथ सत्यवदनं सहकुटुंबं काप्रवनगोत्रस्य राधेयानं नञ्जमनं कृष्णनं च गङ्गानं श्रीकान्तं सबलिनं जोसनं सहकुटुंबं भजिकामगोत्रस्य राधाकृष्णनस्य ममदनस्य दीपकनं वैशरणं वेङ्कटरमणं श्रीरामं सहकुटुंबानं वसुदेवगोत्रस्य श्रीकान्तं च मदनसेनं च मुकुन्दं वनराधनं सहकुटुंबं कौण्डिन्यगोत्रस्य श्रीनिवासनं कृष्णकुमारं हृतिकं श्रीलक्ष्मणं नवीनं च अभिगणं सहकुटुंबानं बालदेवगोत्रस्य पुल्लयनस्य हेमरतं सिद्धार्थसाईजनं च सिद्धार्थसाईचन्द्रनस्य भार्गवीनस्य चारुहासनं स्वरतेजनं सहकुटुंबानं कौण्डिन्यगोत्रस्य श्रीधरगौडनस्य रहितानस्य हर्षवर्धनस्य प्रणयनं सहकुटुंबानं यरुजट्टगोत्रस्य प्रभाकररेड्डनस्य वाणीश्रीनस्य नाग ईश्वररेड्डनस्य सहकुटुंबानं कौण्डिन्यमनगोत्रस्य नरसिंहानस्य सुमित्रणस्य लक्ष्मीपतिनस्य गीतानस्य वेदानस्य
ఆరాధ్యానం సహ కుటుంబానం పులిగోడ్లగోత్రస్య దొడ్డ వెంకటేశ్వరునామ్యస్య వెంకట రత్నం రమేశం సహకుటుంబనం సనాతనగోత్రస్య శ్రీనివాసనామ్యస్య పూర్ణమానామ్యస్య రాహుల్నామ్యస్య రమేశ్వరణం సహకుటుంబనం బలిచట్రగోత్రస్య వెంకటేశ్వరనం లక్ష్మీనామ్యస్య వెంకట సైతన్యం సహకుటుంబనం పులిగోడ్లగోత్రస్య దొడ్డ వెంకటేశ్వరనం వెంకట రత్నం రమేశం సహకుటుంబనం సనాతనగోత్రస్య శ్రీనివాసనామ్యస్య పూర్ణమానామ్యస్య రాహుల్నం రమేశ్వరణం సహకుటుంబనం బలిచట్రగోత్రస్య వెంకటేశ్వరనామ్యస్య లక్ష్మీనామ్యస్య వెంకట సైతన్యం సహకుటుంబనం మురాకులగోత్రస్య విజయకుమారనామ్యస్య నాగలక్ష్మీనామ్యస్య విజయకుమార్ రామ్యస నాగలక్ష్మణ సంతోష్ కుమార్ రామ్స అమసనం తన్మనం శ్రీగణం సాయికరం రాజేశ్వరం జరగడం గుంటగొడగోత్రస్య నాగరాజనామ్యస్య కృష్ణవణస్య వేదనం అఖితం గమరామణం సహకుటుంబనం క్రీడాజలగోత్రస్య శ్రీనివాసనం ధనలక్షణామ్యస్య ఆదిత్యనంస పాదసారథనం సహకుటుంబానం కౌండిన్యగోత్రస్య సునీలనామ్యస్య శ్రీకళానం ధీరజ సంజనం సహకుటుంబనం పెట్టుండశ్వరస్య విజయగోపాలంస లక్ష్మీకుమారం శరత్చంద్రనం రాజశేఖర జయచంద్రనం సహకుటుంబం సుదేశందోరగోత్రస్య నాగభూషణం లలితనామ్యస్య వీరేంద్రనం సమర్షణం అశ్వత్థాం లలితం అధ్యయనం అయ్యందం సహకుటుంబానం దేవగోత్రస్య కుమారబాబునాంస ప్రశాంత్ యజుర్వేద్ కుమార్ రమ్యస్య వెంకట రమణం ఆనందమనం సహకుటుంబం సంగం గోత్రస్య మధుసూదనరామనామ్యస్య పద్మావతినామ్యస్య హరిప్రసాదనామ్యస్య మంజులానామ్యస్య గగనం చిత్రప్రియం నృత్యం దేవిశానం సహకుటుంబం పైడిపాలగోత్రస్య అమరేంద్రరెడ్డి లింగరెడ్డి మహమ్మదినామ్యస్య విజయవాసంత హరిప్రసాద్ ధర్మరెడ్డి మందిరెడ్డి సహకుటుంబం దినచట్రగోత్రస్య కిరణ్ కుమార్ రామేశ్య మాధవన్ చిన్మయ ఆదిత్య లింగం సుభద్రానం సహకుటుంబం భాగ్యాలగోత్రస్య లింగం రావేంద్ర విద్యార్థి సంజయం మణిహాసన్ సహకుటుంబం చండీశ్వరగోత్రస్య వివేకానంద లీలావతినామ్యస్య విక్రమ భద్రం మనసును మర్చినం సహకుటుంబం తలాడిగోత్రస్య శేఖరనామ్యస్య లలితం దీక్షణం సహకుటుంబం కపిల మహర్షిగోత్రస్య రాజేశ్వరనామ్యస్య పుష్పనామ్యస్య అభిషేకం సత్యప్రయాణం సహకుటుంబం మాతృగోత్రస్య వెంకట గోపాల కృష్ణవర్ధన్ సత్యవర్ణకిన్నరాంశ వెంకట సురక్షితాంశ పరణాంశ లీలా హరిప్రాణం సహకుటుంబం మార్కండేగోత్రస్య శ్రీనివాసానంద మాధుల రజనీకానంద నితీశన రజనీకానంద సహకుటుంబం భద్రగోత్రస్య సాయినాథనామ్యస్య మాధవనం సహకుటుంబం కళాంశగోత్రస్య ధర్మేంద్రనామ్యస్య హర్షదాంశ రాధికానంద సహకుటుంబం పైడిపాలగోత్రస్య వరదీక్షణాంశ వెంకట రమణామ్యస్య దుర్గలక్షణామ్యస్య మణికంఠనామ్యస్య నాగలక్షణం సహకుటుంబం భార్గవరజగోత్రస్య వంశీకృష్ణ లలితనామ్యస్య సహకుటుంబం కాశీపురగోత్రస్య పట్టాభిరామారావణామ్యస్య బాలసరస్వతీనామ్యస్య రవికుమారరామ లక్ష్మణం ఆదిత్యారామణం సహకుటుంబం లేచలగోత్రస్య నరసేన లలితనామ్యస్య వరుణకుమారం తరుణం వందనం సహకుటుంబం అక్షంద్రగోత్ర సుబ్రహ్మణ్య పల్లవనామ్యస్య నవ్యశ్రణం సాయిశరణం సహకుటుంబం వినాయకగోత్రస్య శ్రీనివాసం దివ్యాన వల్దేనం సహకుటుంబానం చండీశ్వరగోత్రస్య అశోకనామ్యస్య ప్రేమరతనం రాహులం రాకేశం శ్యామరానంత నిర్మలాకుమారి దివాకమనతనం సహకుటుంబానం రేషల్లగోత్రస్య రాశయానామ్యస్య అజితానామ్యస్య వరుణ్ కుమార్ నామ్యస్య తరుణ్ నామ్యస్య మందనా నామ్యస్య సహకుటుంబానం వినకులగోత్రస్య శ్రీనివాస్ నామ్యస్య దివ్యానామ్యస్య వరుణ్ తేజ్ నామ్యస్య సహకుటుంబానం చండీశ్వరగోత్రస్య అశోక్ నామ్యస్య ప్రేమలతా నామ్యస్య రాహుల్ నామ్యస్య రాకేష్ నామ్యస్య శ్యామరావు నామ్యస్య నిర్మలాకుమారి నామ్యస్య దివాకర్ నామ్యస్య నిదానం సహకుటుంబానం
बसवेश्वरगोत्रस्य रमेशकुमारनन्द सुवर्णानन्दस्य कार्तिकनन्द सहगुणं धर्मजलगोत्रस्य कृष्णयानन्दस्य रमणानन्दस्य शिवानन्द सहगुणं मात्रेगोत्रस्य आदित्यनन्दस्य निहारिकानन्द सहगुणं जयगोत्रगोत्रस्य श्रीधररेड्डिनन्दस्य प्रसन्नलक्ष्मीनन्दस्य सन्तोषरेड्डिनन्दस्य जयश्रेड्डिनन्द सहगुणं सर्वगोत्रस्य महेंद्र यादवनन्दस्य महाराणीनन्दस्य स्नेहानन्दस्य साई शरणनन्दस्य मनोजनन्दस्य मल्लिकार्जुननन्दस्य पद्मानन्द सहगुणं कौशिकगोत्रस्य लोककुमारनन्दस्य संगीतकुमारनन्दस्य हिमानन्दस्य श्रीकाञ्चनन्द सहगुणं श्रीवत्सगोत्रस्य सूर्यकुमारनन्दस्य उषानन्द सन्दीपनन्दस्य महदेनन्द सहगुणं धनाद्रगोत्रस्य धनाभवनन्द आनन्द सौजन्यनन्दस्य तनश्रीलक्ष्मण अम्बिकाश्रीलक्ष्मणं सहगुणं वेदगोत्रस्य रामकृष्णनन्दस्य सीतालक्ष्मणस्य श्रीलक्ष्मणस्य अन्नपूर्णानन्द सहगुणमानम् आर्यगोपालगोत्रस्य वेङ्कटस्वामीनन्दस्य पद्मार्जुनस्य नित्यश्रीनन्दस्य आदित्यनिहाय संजीवन एकपरं सहगुणमानम् अनन्तरेश्वरस्य रतन राजेश्वरनं सहगुणं अक्षिन्द्रगोत्रस्य नरसिंह सौरणस्य लक्ष्मीकान्तनन्दस्य हेमन्तरामस्य लक्ष्मीनामस्य साईजारदानं सहगुणमानम् बेड्डिरेकलगोत्रस्य वेङ्कटरेड्डन् श्रीदेवीनामस्य मन्मितनं सहगुणं लेजन्दगोत्रस्य राघवेश्वररामनन्दस्य पारायण जनाभावनन्द आनन्दनाम्यस्य सौजन्यनाम्यस्य अरुणश्रीलक्ष्मीनाम्यस्य अंबिकाश्रीलक्ष्मीनां सहकुटुम्बानां बेड्डिरेकलगोत्रस्य वेङ्कटरेड्डनन्दस्य श्रीदेवीनाम्यस्य मन्वितानन्दस्य सहकुटुम्बं लेसलगोत्रस्य राघवेश्वररावनन्दस्य रमादेवीनन्दस्य रविकृष्णनन्दस्य जयादेवीनन्दस्य जन्मेनागसायिष्णनं सहगुणं रमणीचक्रवादस्य वेणुमाधवनन्दस्य मोहिनीशान्तिनन्दस्य नित्यसायिष्णनन्दस्य नेत्रसायिष्णनं सहगुणं अनन्तश्वरस्य श्रीनिवासनन्दस्य मञ्जुलानन्दस्य साईकृष्णनन्दस्य अखिलानन्द सहगुणमानं काशीवरेश्वरस्य निखिलनन्दस्य मनोजानन्दस्य सहगुणमानं बालकुलवादस्य महेन्द्ररेड्डनन्दस्य गीतानन्दस्य ऋषिकरेड्डनं सहगुणं झण्डोद्योगस्य रविनन्दस्य राधिकानन्दस्य अविनाशनन्दस्य वीरस्वामिनन्दस्य लक्ष्मीनन्दस्य सहकुटुम्बानां शिवगोत्रस्य शङ्करराजनन्दस्य शैलजानन्दस्य ओङ्कारनन्दस्य शिवानीनन्दस्य सहकुटुम्बानां पुणिकरगोत्रस्य वेङ्कटनारायणनन्दस्य यतिसावित्रीनन्दस्य यतिराजश्रीनिवासनन्दस्य मोहिनीनन्दस्य सहकुटुम्बानां बैडिपालगोत्रस्य कोटवीरवेङ्कटसत्यनारायणनन्दस्य श्रीलक्ष्मीनन्दस्य साई दुर्गाप्रसादनन्दस्य वेङ्कटतेजानन्दस्य सहकुटुम्बानां बैडिपालगोत्रस्य कोटवीरवेङ्कटसत्य नागेश्वरगोत्रस्य श्रीनिवासनन्दस्य स्वातिराणीनन्दस्य निशिकानन्दस्य हर्षिकानन्दस्य सहकुटुम्बानां सत्यकर्मरशिवदस्य आनप्रकाशनन्दस्य नागरेखानन्दस्य योगांशमणिनन्दस्य पाण्डुनन्दस्य हाक्यम्मानन्दस्य सहकुटुम्बानां मार्कण्डेयगोत्रस्य वीरवेङ्कटप्रसादनन्दस्य नागजगदीश्वरीनन्दस्य लावण्यनन्दस्य सत्यवतीनन्दस्य सहकुटुम्बानां गार्गेयगोत्रस्य रामारावनन्दस्य उमावतीनन्दस्य सुरेशनन्दस्य अर्चनानन्दस्य राजेनन्दस्य मनस्वीनन्दस्य हरीशनन्दस्य श्रीनिधिनन्दस्य दिनेशनन्दस्य सहकुटुम्बानां पशुपनेडि गोत्र शरण कुमार हरिगान सरोजनी देवनं सहगुणमानं वरलक्ष्मी गोत्र गंगाधरनन्दस्य वसंत कुमार देवी समितानंद सहगुणमानं कौंडिन्य महागोत्र समर्पणं निजमान दक्षिण सहगुणमानं आसवल गोत्रस्य लक्ष्मी कुमारं सतीशं दुर्गललितं सहगुणं ब्रह्मजा गोत्रस्य बालराजनाम्यस्य रहितं दक्षिणं गायत्रीनं सहगुणमानं मार्कण्डेयगोत्रस्य महेश्वरं श्रीरत्नस्य वैष्णवं सहगुणमानं बसवलगोत्रस्य विष्णुं स्वरूपानन्दस्य प्रेमनन्दस्य सप्तानन्दस्य नागचन्द्रनन्दस्य नितिनकुमारं सहगुणमानं चलिकुणोलगोत्रस्य वेङ्कटरेड्डं वनदानन्दस्य विनयरेड्डनस्य निखिलानन्दस्य विकासरेड्डं सहगुणमानं पुणकशिलगोत्रस्य हरिनाथनन्दस्य परमेश्वरनन्दस्य वेङ्कटहरितानन्द लोहितश्री वेङ्कट अभिरानंद सहकुटुम्बानां मंजरीगोत्रस्य नरसिंहमल्लस्य अभिरानन्दस्य विजयकुमारनन्दस्य हेमन्तकुमारं सहकुटुम्बानां अक्षन्तरगोत्रस्य शङ्कररामस्य वर्तनानन्द नवीनं सहकुटुम्बानां कौण्डिन्यगोत्रस्य पल्लवीनन्दस्य षण्मुखं शत्रुघ्नस्य वासवीनन्दस्य सतीशनन्दस्य ऋत्विजनन्दस्य सरोणीनन्दस्य हरदशनन्दस्य हरिनं सहकुटुम्बानां कौण्डिन्यगोत्रस्य
प्रतापनाम्यस्य रुक्मिणान्यस्य ईशान्यां रमेश चतुर्वेद हेतुप्रसन्नं सहकुटुम्बानां जोगोत्रस्य मङ्गलधरनाम्यस्य माधवीनाम्यस्य सायशेनां सहकुटुम्बानां कौण्डिन्यगोत्रस्य पारिजातनाम्यस्य वेङ्कटेशाम्यस्य मञ्जनाम्यस्य लक्ष्मीप्रसन्नानां सहकुटुम्बानां भिक्षुमश्वेत सत्यनारायणं समादेवनाम्यस्य वरुणकुमारं दिव्यानां राजानां जवानां सहकुटुम्बानां कौण्डिन्यगोत्रस्य प्रकाशं चंद्रकरण अभिष्टवर्धनं धरणक्षं सहस्रं सहकुटुम्बं सौरलोकस्य रवीन्द्रयादनाम्यस्य सरस्वतीनाम्यस्य गजानन शिवानन्दं सहकुटुम्बानां अक्षिन्द्रगोत्रस्य भिक्षुभजनं सत्यमानन्दं श्यामकुमारं साईकुमारं स्वातीनं सहकुटुम्बानां